प्राप्यार्थसिद्ध्यर्थं सकलैश्वर्य कृपाकटाक्षसिद्ध्यर्थं भगवद्भागवत कैङ्कर्य अभिवृद्धि प्राप्तपाप्यार्थसिद्ध्यर्थं विदेशकाले पारङ्ग अभिवृद्धि प्राप्तपाप्यार्थसिद्ध्यर्थम् उद्योग पुनर्पुनर्प्राप्तपाप्यार्थसिद्ध्यर्थं रुक्मणी सत्यभामा गोदासं नवनीतकृष्णस्वामिनः पादारविन्दयो कमलालन्दयोः अष्टाशते विष्णुसहस्रनामार्चनं दृश्यन्मावं विश्वस्मै नमः। वं विष्णवे नमः। वं वषत्कराय नमः। भूतभव्यप्रभुवेन्मा भूतकृतेन्मा भूतप्रदेन्मा वं भावाय नमः। भूतात्मनेन्मा भूतभावाय नमः। भूतात्मनेन्मा परमात्मनेन्मा मुक्तानां परमाध्याय नमः। वं अभ्याय नमः। पुरुषाय नमः। वं क्षेत्रज्ञाय नमः। अक्षराय नमः। योगाय नमः। गदां नेत्राय नमः। प्राणपुरुषेश्वराय नमः। वं नारसिंहभिषे नमः। वं श्रीमदे नमः। वं केशवाय नमः। वं पुरुषोत्तमाय नमः। सर्वस्मै नमः। सर्वाय नमः। शिवाय नमः। स्थानवे नमः। वं बुधादय नित्याभ्याय नमः। शम्भवे नमः। वं भावनाय नमः। वं भर्त्रे नमः। प्रभवे नमः। वं ईश्वराय नमः। वं स्वयंभुवे नमः। शम्भवे नमः। आदित्याय नमः। स्वराक्षाय नमः। वं महाश्वनाय नमः। अनादिदात्रे नमः। धात्रे नमः। धातुत्तमाय नमः। वं अप्रमेयाय नमः। वं ऋषिकेशाय नमः। पद्मनाभाय नमः। वं अमरप्रभुवे नमः। विश्वकर्मणे नमः। मनवे नमः। त्रपष्टाय नमः। स्तपष्टाय नमः। वं स्तवराप्रदाय नमः। मक्राय नमः। शाश्वताय नमः। वं कृष्णाय नमः। वं लोहिताक्षाय नमः। प्रदत्नाय नमः। प्रबुधाय नमः। त्रिगुणात्मने नमः। वं पवित्राय नमः। मङ्गलां परस्मै नमः। ईशानाय नमः। प्राणदाय नमः। प्राणाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। वं प्रजापतये नमः। वं हिरण्यगर्भाय नमः। भूगर्भाय नमः। माधवाय नमः। मधुसूदनाय नमः। ईश्वराय नमः। वं तन्विने नमः। मेधाविने नमः। क्रमाय नमः। क्रमाय नमः। अनुत्तमाय नमः। दुराध्यक्षाय नमः। कृताज्ञाय नमः। कृतये नमः। वं आत्मते नमः। श्रेषाय नमः। शरणाय नमः। शर्मणे नमः। प्रजाभवनाय नमः। हन्त्रे नमः। वं संवत्सराय नमः। विहालाय नमः। वं प्रत्याय नमः। सर्वदर्शाय नमः। झाय नमः। सर्वेश्वराय नमः। सिद्धये नमः। सिद्धाय नमः। सर्वादये नमः। अच्युताय नमः। शाकभये नमः। ममयात्मने सर्वगुणस्थाय वसवे सुमनसे नमः। सत्याय नमः। समात्मने सम्यगाय नमः। वं अमोघाय नमः। पुण्डरीकाक्षाय नमः। शाकृते नमः। रुद्राय नमः। बहिस्रसे नमः। पप्रवे नमः। वं विश्वयोनये नमः। चशिस्रवसे नमः। अमृताय नमः। शाश्वताय नमः। वरोरहाय नमः। महादेवसे नमः। वं सर्वगाय नमः। सर्वद्बाणविश्वक्षेणाय नमः। शनार्दनाय नमः। वं वेदविदे नमः। वेदङ्गाय नमः। अभ्याय नमः। वेदङ्गाय नमः। वेदवते नमः। कव्याय नमः। लोकाध्यक्षाय नमः। सुराध्यक्षाय नमः। धर्माध्यक्षाय नमः। वं कृतात्रुधाय नमः। चतुरात्मने नमः। चतुर्व्यूहाय नमः। वं चतुर्दंष्ट्राय नमः। चतुर्भुजाय नमः। प्राजिष्णवे नमः। भूषणाय नमः। भक्त्रे नमः। वं सहिष्णवे नमः। जगदादि अनघाय नमः। विषयाय नमः। चैत्रे नमः। शिवणे नमः। पुनर्वसे उपेन्द्राय नमः। मामने नमः। प्राप्सु नमः। मोघाय नमः। वं सुषुये नमः। वं ऊर्जिताय नमः। अदीन्द्राय नमः। सर्गाय नमः। दुर्गात्मने नमः। नियमाय नमः। नियमाय नमः। वं वेद्याय नमः। वैद्याय नमः। सदायोगिने नमः। विरक्णे नमः। वं माधवाय नमः। मधवे नमः। वं अदीन्द्रियाय नमः। महामायाय नमः। वं महाबुद्धये नमः। महाबलाय नमः। वं महावीर्याय नमः। महाशक्त्यै महात्युगानन्देश्वरं श्रीमते नमः। वं अमेयात्मने नमः। वं महातदे नमः। महेश्वासाय नमः। महेर्भद्राय नमः। श्रीनिवासाय सदा निरुक्ताय नमः। वं सुरान्ताय नमः। गोविन्दाय नमः। गोविन्दाम्बे नमः। मरीषे नमः। तपनाय नमः। हंसाय नमः। सुपर्णाय नमः। जोगोत्तमाय नमः। वं हिरण्यनाभाय नमः। सुतपसे नमः। पद्मनाभाय नमः। प्रजापय नमः। वं अमृत्यवय नमः। सर्वत्रसे नमः। सिंहाय नमः। वं सन्धात्रे नमः। सन्धिमते नमः। स्त्रियाय नमः। झाय नमः। सुपर्णाय नमः। वं शास्त्रे नमः। विस्तात्मने नमः। वं सुरारिग्नमः। गुरुमाय नमः। धाम्ने नमः। सत्याय नमः। वं सत्यपराक्रमाय नमः। निमिषाय नमः। निमिषाय नमः। वं षट्पिने नमः। आशास्पद उदाहरते नमः। करण्ये नमः। क्रामणे नमः। श्रीमते नमः। न्यायाय नमः। नेत्राय नमः। समराय नमः। सहस्रमुक्ताय नमः। वं विश्वात्मने नमः। सहस्राक्षाय नमः। वं सहस्रपादाय नमः। वं सहस्रपदे नमः। वं आवर्तने निमृदात्मने सम्प्रदाय नमः। समर्थाय नमः। नमः। वं अनिलाय नमः। धरणिधराय नमः। सुप्रसन्नाय नमः। प्रसन्नात्मने नमः। विश्वहृदये नमः। शब्दे नमः। वं सत्कर्त्रे नमः। सत्यवे नमः। साधवे नमः। जह्नवे नमः। नारायणाय नमः। नारायण नमः। असङ्ख्येयाय नमः। अप्रमेयाय नमः। विशिष्टाय नमः। अष्टकते नमः। शशे नमः। सिद्धार्थे नमः। वं सिद्धिसङ्कल्पाय नमः। सिद्धिदाय नमः। सिद्धिसाधने नमः। शाहिने नमः। शवाय नमः। वं विष्णवे नमः। वृषपर्वणे नमः। वं वृषोधराय नमः। वर्धनाय नमः। वर्तमाय नमः। वित्ताय नमः। वं श्रुतिसागराय नमः। सुमुजाय नमः। रुद्राय नमः। वं वाग्ने नमः। महेन्द्राय नमः। वसुधाय नमः। वसुवे नमः। नैकरूपाय नमः। प्रद्रुवाय नमः। अष्टाक्षाय नमः। वं प्रकाशात्मने नमः। वं ओजस्तेजोतिधराय नमः। प्रकाशात्मने नमः। प्रधानाय नमः। रुद्राय नमः। वं स्पष्टाक्षाय नमः। मन्द्राय नमः। वं चन्द्रांशवे नमः। भास्करते नमः। अमृतां सुद्भाय नमः। बाणवे नमः। सशब्दमे नमः। शेषाय नमः। वं औषधाय नमः। जगच्छेदमे नमः। सत्यधर्मपराक्रमाय नमः। भूतभव्यभन्नादाय नमः। भवनाय नमः। भावनाय नमः। अनलाय नमः। वं कामप्रिये नमः कामकृते नमः कान्ताय नमः कामाय नमः कामप्रदाय नमः प्रभवे नमः उदात्त युगावर्ताय नमः नैकमायाय नमः महासनाय नमः तृष्याय नमः व्याप्तरूपाय नमः सहस्रानन्दिष्टाय नमः शिष्टाय नमः शिखण्डिने नमः नैषाय नमः ओं वृषाय नमः क्रोधग्ने नमः क्रोधकर्ताय नमः ओं पुष्पबाहवे नमः ओं महेन्द्राय नमः अच्युताय नमः प्रदिताय नमः ओं प्राणाय नमः प्राणदाय नमः वासवाय नमः अभां निधे नमः अधिष्ठानाय नमः प्रमथ्याय नमः दुष्टाय नमः स्कन्दाय नमः स्कन्दधराय नमः दुर्ध्याय नमः वरदाय नमः ओं वायुवाहनाय नमः वासुदेवाय नमः बृहत्पान आदिदेवाय नमः पुरन्दाय नमः ओं अशोकाय नमः धारणाय नमः धाराय नमः सुराय नमः सुराय नमः जनेश्वराय नमः अनुगोलाय नमः सदावर्ताय नमः पद्मनयक्षाय नमः पद्मनाभाय नमः अरन्दाक्षाय नमः पद्मगर्भणे नमः शरप्रदाय नमः अर्थे नमः ओं रुद्राय नमः धात्मने नमः अक्षाय नमः गरुडध्वजाय नमः ओं अधुराय नमः सर्वाय नमः भीमाय नमः समयेन हविर्हविर्ये नमः सर्वलक्षण्ये नमः लक्ष्मीवदे नमः ओं समित्यज्ञाय नमः ओं क्षराय नमः रोहिताय नमः मार्गाय नमः मेधवे नमः ओं दामोदराय नमः सहाय नमः ओं महीधराय नमः महामायाय नमः जगते नमः अमिताशनाय नमः उद्भवाय नमः शोभनाय नमः देवाय नमः श्रीगर्भाय नमः करणाय नमः ओं कारणाय नमः कर्त्रे नमः कर्त्रे नमः ओं गहनाय नमः गुहनाय नमः व्यवसाय नमः व्यवस्थाय नमः सप्तानाय नमः स्थानाय नमः ध्रुवाय नमः परत्रे नमः वरोष्टाय नमः दुष्टाय नमः पुष्टाय नमः ओं सुभेक्षणाय नमः रामाय नमः विरमाय नमः ओं विरदाय नमः ओं मागाय नमः नेयाय नमः न्याय नमः वीराय नमः सत्यवतां श्रेष्ठाय नमः धर्माय नमः ओं धर्मोत्तमाय नमः वैकुण्ठाय नमः पुरुषाय नमः प्राणाय नमः प्राणदाय नमः प्रणाय नमः प्रणप्रदाय नमः ओं हिरण्यगर्भाय नमः शत्रुघ्नाय नमः व्याप्ताय नमः वायवे नमः ओं अधोक्षयाय नमः रुद्राय नमः सुदर्शनाय नमः कालाय नमः परमेष्टि परिग्रहाय नमः उग्राय नमः संवत्सराय नमः दक्षाय नमः श्रवाय नमः ओं विश्वदक्षिणे विस्ताराय नमः स्थावरस्थान प्रमाणाय नमः बीजाभ्याय नमः अर्थाय नमः अनन्ताय नमः ओं महाकोशाय नमः महाभोगाय नमः महाधनाय नमः ओं अनिर्भिन्नाय नमः स्तविष्टाय नमः भूवे नमः धर्मभाय नमः नक्षत्रे नमः नक्षत्रे नमः शमाय नमः श्यामाय नमः ओं समिहनाय नमः विद्याय नमः विद्याय नमः महाज्ञाय नमः हृदय नमः ओं सत्राय नमः स्थानदाय नमः सर्वदर्शनाय नमः मुग्धात्मने नमः सर्वज्ञाय नमः ज्ञानोत्तमाय नमः सुप्रदाय नमः सुमुखाय नमः सुक्षुभाय नमः सुगोक्षाय नमः ओं सुगदाय नमः मनोहराय नमः जितक्रोधाय नमः वीरभाय उदाराय नमः स्वभानाय नमः स्वसाय नमः व्यापिने नमः नैकात्मकृते नमः श्लाय नमः श्लेय नमः ओं रत्नगर्भाय नमः धनेश्वराय नमः धर्मकृते नमः धर्मकृते धर्मिणे नमः सदय सदय नमः अक्षराय नमः ओं अक्षराय नमः विख्यात्रिं सहस्रांशं दात्रिं दक्षिणे नमः ओं कपस्थने सत्वत्साय नमः सिंहाय नमः भूतमहेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवेशाय नमः देवपुत्राय नमः गोप्त्रे नमः गोप्त्रे नमः ज्ञानोत्तमाय पुरातनाय नमः शरीरप्रदाय नमः भोक्त्रे नमः कवीन्द्राय पूरी दक्षिणाय नमः सोमाय नमः दासाय शोभनाय नमः पूजिताय नमः ओं पुरुषोत्तमाय नमः ओं मणियाय नमः जयाय नमः सत्यसन्धाय नमः दासाय सात्वतां जीवाय नमः ओं विनीताक्षाय नमः मुकुन्दाय नमः अमितक्रमाय नमः कम्बोनिधे नमः मुनन्दात्मने नमः महादेशाय नमः ओं अजाय नमः ओं स्वाभ्याय नमः जितान्तराय नमः प्रमोदनाय नमः नन्दाय नमः नन्दाय नमः नन्दाय नमः ओं सत्यधर्मिणे त्रिविक्रमाय नमः महर्षे नमः ओं कपिलाचार्यकृतज्ञे नमः वेदनिपते नमः त्रिशां त्रिपदाय नमः त्रिसाध्यक्षाय नमः महाशङ्काय नमः कृदान्तकृते नमः महावराहाय नमः गोविन्दाय नमः ओं सुषेणाय नमः कटकागते नमः ओं गुह्याय नमः कबीराय नमः गगनाय नमः गुप्ताय नमः चक्रधराय नमः दशे नमः स्वाङ्गाय नमः मुजिताय नमः ओं कृष्णाय नमः ओं त्रिडाय नमः सङ्कर्षणाय नमः अच्युताय नमः ओं वरुणाय नमः वारुणाय नमः पुष्पराक्षाय नमः वनसे नमः ओं भगवने नमः वग्ने नमः आनन्दिने नमः नमान्यहलायताय नमः आदित्याय नमः ज्योतिरात्याय नमः शैष्याय नमः गतिसत्तमाय नमः ओं सुधन्नवे नमः ओं कण्डवरसवे नमः त्वप्रदाय नमः त्वत्पुरुषे नमः सर्वव्यासाय नमः शस्पदे नमः अधिधो निजे नमः त्रिसाम्ने नमः सामगाय नमः साम्ने नमः निर्वाणाय नमः वैष्णाय नमः वंशाय नमः सन्न्यासकृते नमः शमाय नमः शान्ताय नमः निष्ठाय नमः ओं शान्त्यै नमः परायणाय नमः शुभङ्गाय नमः शान्तिदाय नमः श्रेष्ठाय नमः गुन्दाय नमः कुबलेशाय नमः ओं गोविन्दाय नमः गोप्त्रे नमः शावाक्षाय नमः वृषप्रियाय नमः निर्विघ्नाय नमः नुब्धात्मने नमः संक्षेत्राय नमः शङ्करे नमः ओं शिवाय नमः श्रीवत्साय नमः श्रीवासाय नमः श्रीपदे नमः श्रीपदाम्बराय नमः ओं श्रीदाय नमः श्रीदाय श्रीशाय नमः श्रीनिवासाय नमः श्रीनिधे नमः ओं श्रीभावनाय नमः श्रीधराय नमः श्रीधराय नमः श्रेयसे नमः श्रीमदे नमः लोकाध्यक्षाय नमः ओं स्वङ्गाय नमः ओं सदानन्दाय नमः नन्दिने नमः ज्योतिर्गणेश्वराय नमः जितात्मने देयात्मने सत्कृत्रे नमः ओं छिन्न संशयाय नमः उदीर्णाय नमः ओं सर्वदर्शिने नमः निशाय नमः शाश्वतभूषणाय नमः भूषणाय नमः ओं बुधे नमः ओं शोभाय नमः शोभनाशाय नमः चिष्मदे नमः चिताय नमः कुम्भाय नमः ओं विशिदात्मने नमः शोधनाय नमः रुक्ताय नमः प्रमथ्याय नमः प्रद्युम्नाय नमः अमितविक्रमाय नमः कालनिमिग्ने नमः वीराय नमः शौर्याय नमः ओं सूरजनेश्वराय नमः त्रिलोकात्म त्रिलोकेशाय नमः केशवाय नमः केशवने नमः हरये नमः ओं कामदेवाय नमः कामबालाय नमः ओं कान्ताय नमः विष्णवे नमः वीराय नमः। आनन्दाय नमः धनञ्जयाय ब्रह्मण्याय नमः ब्रह्मणे नमः ब्रह्मणाय नमः ओं ब्राह्मणे नमः ओं ब्रह्मज्ञाय नमः ब्रह्मज्ञानाय नमः ओं ब्रह्मविदे नमः ब्रह्मणाय नमः ब्राह्मणप्रियाय नमः ब्रह्मज्ञाय नमः ब्रह्मणप्रियाय नमः ओं महाक्रमाय नमः महाकर्मणे महातेज महारगाय नमः महाकृतये नमः ओं महायज्ञे महायज्ञाय नमः ओं महाभिषेय नमः स्तभ्याय नमः स्तवप्रियाय नमः स्तोत्राय नमः ओं स्तुते नमः स्तोत्राय नमः रणप्रियाय नमः पूर्णाय नमः प्रेत्राय नमः पुण्याय नमः पुण्ये धनामय मनोज्योतित्रसुप्रदाय नमः वासुदेवाय नमः शिवसुमनसे नमः ओं शय नमः शय नमः सत्कृते नमः ओं सत्कृते नमः सत्ताय नमः सत्पुताय नमः सत्परायणाय नमः सुरसेन नमः यदुश्रेष्ठाय नमः शन्निवासाय नमः सुयावासाय नमः भूतावासाय नमः ओं वासुदेवाय नमः ओं सर्वासु निलयाय नमः अनलाय नमः तर्पज्ञाय नमः ओं तर्पदाय नमः तृप्ताय नमः तृप्तराय नमः पराजिताय नमः महामुक्तिने नमः ओं दीप्तमुक्ति अमूर्तिने नमः अनेकमुक्ति अभ्याय अव्यक्ताय नमः शतमुक्तिने सनातन एकस्मिन् एकस्पाय कायकस्मै यस्मै तस्मै नमः ओं पदयोत्तमाय नमः लोकमन्तवे लोकनाथाय माधवन् भक्तवत्सल स्वर्णवर्णाय नमः व्यङ्गाय नमः राङ्गाय नमः चन्दनाङ्गदे नमः वीरग्ने नमः ओं क्षमाय नमः शून्याय नमः ओं गताक्षिणे नमः श्राय नमः शलाय नमः मानिदे नमः मानदाय नमः मान्याय नमः ओं लोकस्वामिने त्रिलोककृते नमः सुमेश मेधाय नमः धन्याय नमः सत्यमेधराधराय तेजोकृताय नमः त्रिधीधराय नमः ओं सर्वत्र साम्बराय नमः प्रखराय नमः निक्राय नमः विक्राय नमः नैकष्णाय नमः कदाक्रशाय नमः चतुर्मूर्ते नमः चतुर्भावे चतुर्व्यूहाय नमः चतुरात्मने चतुर्भावाय चतुर्गते एकते समात्मने अनिरुद्धात्मने नमः दुराय नमः दुरधिक्रमाय नमः दुर्लभाय नमः दुर्गमाय नमः दुर्गाय नमः ओं दुरावासाय दुरारिक्नं शुभङ्गाय लोकसारङ्गाय नमः सुन्दर दन्तवर्तनाय नन्दकर्मणे महाकर्मणे नृतकर्मणे कृतागमाय उद्भाय नमः सुन्दराय नमः ओं रत्ननाभाय नमः सुलोचनाय नमः खाय नमः आसनाय शृङ्गिणे नमः जयन्त्याय नमः सर्वज्ञाय नमः सर्वं अक्षोभ्याय नमः सर्वागीश्वरेश्वराय महारदाय महाकर्ताय महाबुधाय महानिधे गुन्दाय गुन्द्राय नमः ओं भर्जन्याय नमः भावनाय नमः मणिलाय नमः अमृतभिषे नमः अमृतांसाय नमः सर्वज्ञाय नमः सर्वतोमुखाय नमः सुलभाय नमः सुहृदाय नमः शुद्धाय नमः शत्रुविदे नमः ओं शत्रुतापनाय नख्योदर उदुम्बराय नमः श्रुताय नमः शाण्वाध्यक्षाय नमः सहस्राक्ष सप्तैदशे नमः सप्तवाहनाय नमः मूर्ति अनघाय नमः चुष्म भयकृते भयनाशनाय अनवे नमः बृहदे नमः कृशाय नमः स्थूलाय नमः गुणप्रदे नमः निर्गुणाय नमः महदे नमः तृतीयाय नमः स्वरूपाय नमः स्वात्याय नमः प्राक्वंशाय नमः सप्त पारप्ताय नमः गदिशाय नमः योगिने नमः ओं योगीशाय नमः ओं आश्रमाय नमः श्रमाय नमः शमाय नमः सुवर्णवायुवाय नमः धनुर्धराय धनुर्वेदाय नमः दण्डाय नमः दमित्रे नमः ओं अपराजिताय नमः सर्वसहाय नमः नियत्राय नमः ओं नियमाय नमः यमाय नमः सत्पते नमः सात्विकाय नमः सत्याय नमः सत्पर धर्मपरायण अभिप्राय नमः प्रियर्हाय नमः अर्हाय नमः प्रियकृते नमः प्रीतिवर्तनाय नमः व्यासगते नमः ज्योतिषाय नमः शुच्याय नमः सुतपसाय नमः अभ्यय नमः वे नमः ओं विरोचनाय नमः सूर्याय नमः सवित्राय नमः प्रबलोषानन्दाय नमः सुतपसाय नमः भोक्त्रे नमः सुगदाय नमः ओं नैकजाय नमः क्रजाय नमः निर्विण्णाय नमः सतां श्लोकाधिष्ठाय नमः ओं अद्भुताय नमः सनातनाय सनातधनधमाय नमः ओं कपिलाय नमः कपिलाय नमः अभ्याय नमः स्वस्ति स्वस्तिकृते स्वस्ति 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 दक्षिणे नमः ओं अरौद्रे नमः कुण्डले नमः चक्रिणे नमः विक्रमणे ऊर्जिताश्राय सप्ताधिकाय नमः सप्तसाय सुशीयाय नमः ओं सर्वरीगर अक्रुराय वैष्णव दक्षिणाय दक्षिणाम्बराय नमः मृत्पद्माय नमः दवयाय नमः पुण्यश्रवणकीर्तनाय नमः दुष्स्वप्नाशनाय नमः ओं वीरग्ने नमः रक्षणाय सत्यजीवाय पर्यावर्तिताय आनन्दरूपाय आनन्दश्रेय चिदमन्यव भयाभयव चतुश्रेय कपिरात्मदिशाय नमः व्याधिशाय नमः दिशाय नमः ओं भूर्भुवाय नमः लक्ष्म्यै नमः ऋषिराङ्गाय नमः जनया जन्मादय भीमा भीम पराक्रमाय नमः आधारनिलयाय नमः दात्रे पुष्पसाय नमः प्रजाय नमः उत्वगाराय नमः सप्तसाराय प्राणदाय प्राणवाय नमः प्राणाय नमः प्राणनिलयाय नमः अनप्ताय नमः प्राणदेवाय नमः प्राणजीवाय नमः ओं दत्ताय नमः दत्तविदय एकात्मने नमः जन्मदुराय नमः भूर्भस्त्रं दाराय नमः सत्राय नमः पितामहाय नमः विज्ञाय नमः जपदाय नमः ज्ञानाय नमः गङ्गाय नमः गवागनाय नमः एककृताय नमः जकृताय नमः ज्ञानाय नमः गभ्याय नमः ज्ञासाधनाय ज्ञानन्दकृताय नमः योग्याय नमः नाय नमः ओं अन्नदाय नमः आत्मीय नमः स्वयं जाताय नमः वैज्ञानाय सामकाय नमः सेवके देवकीनन्दनाय नमः श्रेष्ठाय नमः सिद्धपावनाय संज्ञे नमः नन्दिने नमः शुक्रे नमः साधनाय नमः गदाभ्राय रदाङ्गमक्षोभ्याय नमः सर्वप्रणोदाय नमः ओं वनमालीगते शाङ्गे शङ्गे शक्ते शनन्दके श्रीमान् नारायण विष्णु वासुदेवो विरक्षतु। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजाहं त्वा सर्वावेभ्यो मोक्षयिष्यामः श्वः कन्नन् कलिनै नन्नुं मणमुडि என்னும் திருநாமம் தின்னம் நாரணமே சர்வம் நவநீதமயம் நவநீத கிருஷ்ணன் கடாட்சமென்றும்.